नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। यमन् राष्ट्रस्य कारागृहे मृत्युदण्डं विधीय स्थितां निमिषप्रियायाः मोचनार्थं चर्चां नेतुम् अस्याः परिवारः एव पर्याप्तं भवतीति केन्द्रसर्वकारः सर्वोच्चन्यायालये न्यवेदयत्। यदि बाह्यसङ्घटनाः चर्चां कुर्वन्ति चेत् तदस्याः मोचने विपरीतफलं भविष्यति इति सर्वोच्चन्यायालये केन्द्रसर्वकार अटॉर्नी जनरल निवेदयामास। चर्चायां निमिषप्रियायाः परिवारः एकं पुरुषम् एतदर्थं नियुक्तवान् अस्ति। अपरः जनः एतासु चर्चासु भागभाग् भवितुं न अभिलषणीयम्। हदस्य तलाल अब्दु महदेः भ्राता अब्दुल हत्ताफ महदी वधशिक्षां विना नान्यत् किमपि पुनरपि न स्वीकार्यम् इत्युक्त्वा फेस्बुक द्वारा कैरल्याम् अरबिक भाषायां च विशदीकरणं कृतवान् आसीत्। भारतराष्ट्रस्य ताल्पर्यम् आर्जयितुं बंगलादेश सर्वकारस्य तात्कालिक उपदेष्टा श्री मुहम्मद यूनस सहस्र किलो भारयुक्तः बंगलादेश हरिभंग आम्रफलानि भारत प्रधानमन्त्रिणे श्री नरेंद्र मोदी महोदये प्रेषयति स्म। कार्ये अनुकूले सति बंगलादेश राष्ट्रं प्रति भाषणं कर्तुं सन्नद्धः अस्ति इति विदेशकार्यमन्त्रिणः श्री जयशंकर महोदयस्य प्रस्तावनायाः पश्चादेव आम्रफलानां प्रेषणम् आसीत्। एतद्रीत्या पश्चिमबंगाल मुख्यमंत्री श्रीमती ममता बनर्जी तथा त्रिपुरा मुख्यमंत्री माणिक साहा महोदयाय अपि आम्रफलानां प्रेषणं सञ्जातम् अस्ति। धन्यवादः।